ओम शिवशक्ति संहारंभां भास्कराचार्य मध्यमाम् अस्मत् श्रीनाथ पर्यन्तां वन्दे गुरु परंपराम्. We'll start. I think Shubha will join later maybe. So we stopped at 20 last time, right? So we'll continue from 21. Priya and Amuchichi, you can be students for the first half. Okay. Okay. 21. Vajra hasta tathai vaindri गज राजोपरि स्थिता प्राप्ता सहस्र नयना यथा शक्रस्तथैव सा. वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्र नयना यथा शक्रस्तथैव सा. If you want to go first, or I will? Go ahead, Priya. Okay. Vajrahasta thadaivaindri gajarajo paristhitha prapta sahasra nayana yatha shakrastathaiva sa. Vajrahasta thathaivaindri gajarajo paristhitha prapta sahasra nayana yatha shakrastathaiva sa. Vajrahasta thadaivaindri gajarajo paristhitha प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा. वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा. Tataha, so put the if there. Tataf parivritas tabhir ishano. If you want to break it, you can break it at the ra there. So tabhir ishano deva shakti bihi hanyantam asuraha is there. So put a ish there. Asurash shigram mama prityah chandikam. Tataf parivritastabhirishano deva shakti bihi hanyantam asurash shigram mama prityah chandikam. Tatah parivritastabhir ishano devashaktipihi hanyandamasuraashikram mama prityah chandikam. Tatah parivritastabhir ishano devashaktipihi hanyandamasuraashikram mama prityah chandikam. ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकाम्. ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकाम्. Tato devi longi devi sharirat tu vinish krantati bhishana chandika shaktir atyugra, you can say it together, but you can, the breaking is shaktir atyugra. So chandika shaktir atyugra shiva shata ninadhini. Tato devi shariratu vinishkrantati bhishana chandika shaktiratyugra shiva shataninadhini. Tato devi shariratu vinishkrantadibhishana chandika shaktiratyugra shiva shataninadhini. Tato devi shariratu vinishkrantadibhishana chandika shaktiratyugra shiva shataninadhini. ततो देवी शरीरात्तु विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी. ततो देवी शरीरात्तु विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी. Sa chaha dhumra jhatilam. That place you can break it at three places. One is at that me, you can break it as jatilam ishanam aparajita if you want to break it, or you can say the whole thing together. So jatilam ishanam aparajita duta tvam gacha bhagavan parshvam shumbha nishumbhayoho. Sa chaha dhumra jatilam ishanam aparajita
दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः सा चाह धूम्रजटिलम् ईशानम् अपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः सा चाह धूम्रजटिलम् ईशानम् अपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यम इंद्रो, that place you can break it at that me, त्रैलोक्यम इंद्रो लभताम देवाहा, so put a is there, devas santu havir bhujaha यूयम प्रयात पातालम यदि जीवितुम इच्छत त्रैलोक्यमिन्द्रो लभतां देवा सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुम् इच्छतः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बला वले पाद थ छेद, so that you can break it to ched bhavanto, so in some places the d and b are together, so bala vale padha tha ched bhavanto yuddha kankshinaha tada gacchata tripyantu machivaha is there, so put a if machivah pishitena vaha बला बले पादत चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्चिवाः पिशितेन वः बला वले पादत चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्चिवाः पिशितेन वः पिशितेन वः बलावले पादथच्चेत् भवन्तो युद्धकाङ्क्षिणः sorry, one correct, that's ing sound there, kangshinah, not in काङ्क्षिणः, okay, yeah, correct. बलावले पादथच्चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्चिवाः पिशितेन वः बलावले पाददच्छेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्चिवाः पिशितेन वः बलावले पाददच्छेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु
तदा गच्छद तृप्यन्दुमच्छिवः पिशितेनवः यतो नियुक्तो धौत्येन तया देव्या शिवः is there is so Shivas Swayam Shiva Dutiti. So first is a long T, second is a short T. So Dutiti Lokes Mims. So Lokes Mims. Yeah, so Lokes is there, is there. And then you have a mim, right? So me with a im. So Lokes Mims Tataha. So and then put a is there. So tatas sa khyatim agatha. So that word just say it slowly so you get it. Yato niyukto dhautyena taya devya shivaswayam shivadutiti lokesmims tatas sa khyatim agata. यतो नियुक्तो दौत्येन तया देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता यतो नियुक्तो दौत्येन तया देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः साक्ष्यादिमागता यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः साक्ष्यादिमागता Tepi shrutva vacho devyaha. So put ish devyash sharva khyatam mahasuraha amarsha purita jagmur yatra katyayani sthitha. Tepi shrutva vacho devya sharva khyatam mahasuraha Amarsha purita jagmur yatra katyayani sthitha. तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता. So the next couple of stanzas are a little bit of tongue twisters. So tataha, so put if that tataf pratamam evagre shara shakt yushti. So that one shaktrishti. So shaktrishti. So the best way to say it in English, if I have to say it, it will be shara shak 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 trishti thrUshti trishti. So shara shak trishti vrishti bihi. Okay, that's the closest you can say in English. Vavarshur uddhatam, or you can say it together. Vavarshur uddhatam arshas tam devi mamararayaha. I'll say that slowly. Tataf pratama mevagre shara shaktrishti vrishti bihi Vavarshuruddatam arshas tam devi mamararayaha. ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुत्थतामर्षास्तां देवीममरारयः ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुत्थतामर्षास्तां देवीममरारयः. You said it correctly only, but the second line, don't give too much of a pause between Vavarshur and Uddata. So that is the right break only, but don't pause too much.
That's all. So, Okay. Vavarshurutha Damarshas. Okay. That's it. Yeah. ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुद्धदामर्षास्तां देवीममरारयः ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुद्धदामर्षास्तां देवीममरारयः Sa cha tan prahitan bhanan in sound bhanan chula shakti parash vadhan chicheda leelayadmata. So there's a ya and then there's a double that s kind of thing in Sanskrit. So again that a is coming. So leelayadmata danur muktair maheshubihi. Sachatan prahitan banan chula shakti parashvadhan chicheda leelayadmata dhanur muktair maheshubihi. Sajatan Prahitan Banan Chula Shakti Parashvathan Chichedalilayatmada Thanur Muktair Maheshubhi. Sajatan Prahitan Banan Chula Shakti Parashvathan Chichedalilayatmada Thanur Muktair Maheshubhi. साचतान् प्रहितान् बाणान् शूलशक्तिपरश्वथान् चिच्छेदलीलयात्माद धनुर्मुक्तैर्महेषुभिः साचतान् प्रहितान् बाणान् शूलशक्तिपरश्वथान् चिच्छेदलीलयात्माद धनुर्मुक्तैर्महेषुभिः Tasyagra tas tatha kali shula patha vidharitan khadvanga poti tamsh charin kurvati vyacharathadha. Tasyagratas kali shula patha vidharitan khadvanga poti tamsh charin kurvati vyacharathadha. Tasyagratas Kali Shulapada Khadvanga-pothitamscharin kurvati vyacharattada. Tasyagratas Kali Shulapada Khadvanga-pothitamscharin kurvati vyacharattada. तस्याग्रदस्तदा काली शूलपादविदारितान् खड्वाङ्गपोदिदांश्चारीन् कुर्वती व्यजरत्तदा तस्याग्रदस्तदा काली शूलपादविदारितान् खड्वाङ्गपोदिदांश्चारीन् कुर्वती व्यजरत्तदा Kamandha lujhala kshepa hata viryan hatau jasaha brahmani chakaroch, each sound chakaroch chatrun yena sma dhavati. Kamandalu jalakshepa hata viryan hatau jasaha brahmani chakaroch chatrun yena sma dhavati. Kamandalu Jalakshepa Hata Viryan Hatojasaha Brahmani Chakarochatrun Yena Smathavati. Kamandalu Dhavati is a short e there at the end. Dhavati, okay. Kamandalu Jalakshepa Hata Viryan Hatavujasaha Brahmani Chakarochatrun Yena Smathavati. कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणि चागरोच्छत्रून् येन स्मदावति कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणि चागरोच्छत्रून् येन स्मदावति. I think this stanzas people find it very tough, but you all found it really easy. I think it's all the Narayaniam hard work is paying here. I think after having read more complicated ones. I feel Narayaniam simpler than Devi Mahatmya. I don't know, somehow maybe my feeling. What? No kidding. Yeah, really. Yes. Really. I agree. I think agree Narayaniam is too. way simpler. Yeah, Raman is very similar than this actually. Devi Mahatmya is very tough.
Devi Mahatmyam is tough? So the Narayaniam lavanda, there are, I don't find any tongue twisters in Narayaniam. I find more tongue twisters in Devi Mahatmya. That is my observation. 36th chapter, 74th, 75th, and all are tough chapters, right? No, those are not tough. Oh I my God. agree too. I agree Devi too. Mahatmyam is so easy compared to Narayaniam. I thought you will all feel the other way around. You know, this Devi Mahatmyam is not tough at all. No, so the tune is fine. The tune is easy, but the words are, a lot of these, like today, some of the paragraphs here, they're difficult. They're tongue twisters. Yeah, but I think you all did good, because I know people who struggle in this particular page. That's why I gave you a forewarning saying the next couple of stanzas are going to be tough, because a lot of people found it tough. But I didn't even have to correct, right? Like, but it could also be, Rajesh, that Narayaniam we have practiced quite a bit, and we've done so many Parayanams, so we are kind of familiar with it, so we find it easy. I haven't come to that level yet. Yeah. No, but I can tell you, Devi Mahatmyam is relatively way easier than Narayaniam. I don't know. Maybe we'll see. Hopefully you'll get to that level too. You'll find both easy. Right now we think Narayaniam is easier. That is okay. Anyway, that is surprising. Okay. Okay. So Maheshwari Trishulena Tatha Chakrena Vaishnavi Longi Daitya in sound again. Daityan Jaghana Kaumari Tata Shaktyati Kopana. Maheshwari Trishulena Tata Chakrena Vaishnavi Daityan Jaghana Kaumari Tata Shaktyati Kopana. Maheshwari Trishulena Tatha Chakrena Vaishnavi Daityan Jaghana Kaumari Tatha Shakyati Kopana. Maheshwari Trishulena Tatha Chakrena Vaishnavi Daityan Jaghana Kaumari Tatha Shakyati Kopana. Maheshwari Trishulena Tatha Chakrena Vaishnavi Daityan Jaghana Kaumari Tada Shakyati Kopana. Maheshwari Trishulena Tatha Chakrena Vaishnavi Daityan Jaghana Kaumari Tatha Shakyati Kopana. Aindri Longi Kulisha Pathena Shatasho Daitya Dhanavaha Petur Vidaritaha. So put a if there. Vidaritaf Pritvyam. So the th which is there is a half ta. So it's more like Pritvyam. Okay. Rudhi Raugha Pravarshinaha. Aindri Kulisha Patena Shatasho Daityadhanavaha Petur Vidaritaf Pritvyam Rudhi Raugha Pravarshinaha. Aindri Kulisha Patena Shatasho Daityadhanavaha Petur Vidaritaf Prithvyam Ruthi Raukha Pravarshinaha. Aindri Kulisha Patena Shatasho Daityadhanavaha Petur Vidaritaf Prithvyam Ruthi Raukha Pravarshinaha. Aindri Kulisha Patena Shatasho Daityadhanavaha Pedur Vidaritaf Pridvyam Rudirauga Pravarshinaha. Aindri Kulisha Patena Shatasho Daityadhanavaha Pedur Vidaritaf Pridvyam Rudirauga Pravarshinaha. Tunda Prahara Vidvasta Damshtra Grakshata Vakshasaha Varaha, not Varaha, Varaha Murtya Nyapatamsh. So Nyapatam-ish, Nyapatamsh Chakrena cha Vidharitaha. Tunda Prahara Vidvasta Damshtra Grakshata Vakshasaha Varaha Murtya Nyapatamsh Chakrena cha Vidharitaha. Tunda Prahara Vidvasta Damshtra Grakshata Vakshasaha Varaha Murtya Nyapatam Chakrena cha Vidaritaha. Tunda Prahara Vidvasta Damshtra Grakshata Vakshasaha Varaha Murtya Nyapatam Chakrena cha Vidaritaha.
तुण्डप्रहार विध्वस्ता दंष्टाग्रक्षदवक्षसः वाराहमूर्त्यान्यपदंश्चक्रेण च विदारिताः तुण्डप्रहार विध्वस्ता दंष्टाग्रक्षदवक्षसः वाराहमूर्त्यान्यपदंश्चक्रेण च विदारिताः Nakhair vidari tamsh, again im and ish, tamsh chanyan bhakshayanti mahasuran narasimhi chacha rajau nadha purna digambhara. Nakhair vidharitamश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादा पूर्ण दिगंभरा. नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादा पूर्णदिगम्बरा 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 Chandata. So remember the word attahasam, right? So similarly, Chandata hasair asuraha. So Chandata hasair asuraha. So put the ish there. Asurash Shiva dhutya bhidushitaha petuhu. So put the if there. Petuf prithvyam. Now this one is a full T. Last time was prithvyam, right? In the previous one, this is prithvyam. Patitams tamsh chakha data sa thada. Chandataha sairasurash shivadutya bidushitaha petuf prithvyam patitams tamsh chakha data sa thada. चण्डाटः सैर् असुरा शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्चखादाथ सा तदा चण्डाटः सैर् असुरा शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्चखादाथ सा तदा चण्डाटः सैरसुराः शिवदूत्यभिदूषिताः पेदुः पृथिव्यां पतितांस्तांश्च गाधात सा तदा चण्डाटः सैरसुराः शिवदूत्यभिदूषिताः पेदुः पृथिव्यां पतितांस्तांश्च गाधात सा तदा इति मातृ गणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर् देवारि सैनिकाः इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर् देवारि सैनिकाः इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारि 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 सैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृ गणार्दितान् योद्धुम् अभ्याययौ, if you want to break it, योद्धुम् अभ्याययौ
क्रुद्धो रक्तबीजो महासुरः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः पलायनपरान् दृष्ट्वा दैत्यान् गणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर् यदा भूमौ पतत् यस्य शरीरतः समुत्पतति मेदिन्यां तत् प्रमाणस्तथासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तथासुरः रक्तबन्धुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे स गदा पाणिर Indra. If you want to break it, you can break it there. Gada Panir Indra Shaktya Mahasuraha Tatash Chaindri Swa Vajrena Rakta Bijam Atadayat. What you can say it together? Bijam Atadayat. Yuyudhe Sagada Panir Indra Shaktya Mahasuraha Tatash Chaindri Swa Vajrena Rakta Bijam Atadayat. युयुधे स गदापाणिर् इन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् युयुधे स गदापाणिर् इन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेना हतस याशु short u याशु बहु सुस्राव शोणितम samut tastus, so double th is coming there, samut tastus tato yodhas tadrupas tat parakramaha kulishena hatasyashu bahu susrava shon. Can you repeat the second line once more? Yeah. Samut tastus tato yodhas tadrupas, or you can say it together, tadrupas tat parakramaha. Okay. Kulishena hatasyashu bahu susrava shonitam samuttastus tato yodhas tadrupas tat parakramaha. कुलिशेना हतस्याशु बहु शुश्रावशोणितं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेना हतस्याशु बहु शुश्रावशोणितं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः.
कुलिशेनाहतस्याशु बहुशुश्रावशोणितम् समुत्तस्तुस्तदो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेनाहतस्याशु बहुशुश्रावशोणितम् समुत्तस्तुस्तदो योधास्तद्रूपास्तत्पराक्रमाः. So, Uma and Gopiji, can you be students? Next half. Sure. Yavantaha. So put a if there. Yavantah patitas tasya sharirad rakta bhindavaha. That's the easiest way to break it. You can either say sharirad dhrakta, but that will be complicated. So sharirad rakta bhindavaha. Again, tavantaha. So put if again. Tavantah purusha jatas tadvirya bala vikramaha. Rajesh, in the first line, Sharir Ra Drakta Chollakurada. No, sharirad rakta. Okay. Yeah, I'm saying that's what I'm saying. You can break it at that sharirat rakta bhindavaha. That's the easiest. You can say drakta, but if you're able to say it sharirat drakta bhindavaha, that's also fine. It's the same thing. It'll eventually land up the same if you say it together. Okay. Yavantah patitas tasya sharirat drakta bhindavaha tavantah purusha jatas tadvirya bhala vikramaha. यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्या बलविक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्या बलविक्रमाः. Yeah, that's a virya, not virya. Okay. Yeah. यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावतः पुरुषा जातास्तद्वीर्य बलविक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावतः पुरुषा जातास्तद्वीर्य बलविक्रमाः. The second line is tavanta. In sound is there. Tavanta. तावन्त. Yeah, correct. Te chapi yuyudhus tatra purusha rakta sambhavaha samam matru birat yugra shastra patati bhishanam. Te chapi yuyudhus tatra purusha rakta sambhavaha samam matru birat yugra shastra patati bhishanam. ते चापि युयुधस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपाताति भीषणम् ते चापि युयुधस्तत्र पुरुषा ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपाताति भीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातादिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातादिभीषणम्. Uma, you said matru, it's matru. That the u sound will not come there. Just matru. Okay. Okay. Punascha vajra patena kshata masya shiro yada vavaha raktam purushas tato jataha. So put the is again. Jatas sahasrashaha. Punascha vajra patena kshata masya shiro yada Vavaha raktam purushas tato jata sahasrashah. Punascha vajrapatena vajrapatena shatamasya shiro yada vavaha raktam purushas tato jata sahasrashah. Punascha vajrapatena shatamasya shiro yada Vavaha raktam purushas tato jata sahasrashah.
पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभि जगान ह गदया ताडयामास ऐन्द्री तम सुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्री तम सुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् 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 वैष्णवी चक्र भिन्नस्य रुदिर स्राव संभवैः सहस्रशो जगत् व्याप्तं तत् प्रमाणैर्महासुरैः वैष्णवी चक्र भिन्नस्य रुदिर स्राव संभवैः सहस्रशो जगत् व्याप्तं तत् प्रमाणैर्महासुरैः वैष्णवी चक्र भिन्नस्य रुदिरस्राव संभवैः सहस्रशो जगत् व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्र भिन्नस्य रुदिरस्राव संभवैः सहस्रशो जगत् व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्र भिन्नस्य रुधिरस्राव संभवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्र भिन्नस्य रुधिरस्राव संभवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी लॉन्गी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जगान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः put is there दैत्यस सर्वा एवा हनत् पृथक् ik sound पृथक् मातृ there's a double r there so matru and then there's a visarga so put the ich sound matru kopa samavishto rakta bijo mahasuraha सचापि गदया दैत्य सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक्
मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्व एवाहनत् पृथक् सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः Gopiji, that again, and matru, so just give it one more stretch there, double r there. मातृः Matru, okay मातृ okay yeah, स चापि गदया दैत्यः सर्व एवाहनत् sarva. सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः And again, that matru, just say it one more time, that word. मातृ Yeah, it's a double r. So matru, so one is, but it's just one, it's matru. So matru is like saying it two times. That no r. after matru is there a ich after that Yeah, matru, yes. मातृः It's not the visarga, yeah. Okay. मातृः okay तस्या हतस्य बहुधा शक्ति शूलादि भिर्भुवि पपात यो वै रक्तौघस्तेना संछत शोसुराः तस्या हतस्य बहुधा शक्ति शूलादि भिर्भुवि पपात यो वै रक्तौघस्तेना संछत शोसुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेना संछतशोऽसुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेना संछतशोऽसुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात यो वै रक्तौघस्तेना संचत शोसुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपात यो वै रक्तौघस्तेना संचत शोसुराः Taischa surasrik, ik sound there. Taischa surasrik sambhutair. You can break it at the dra if you want. Sambhutair asurai, if you want to say it. So sambhutair asuraihi is there. So put a is. So taischa surasrik sambhutair asurais sakalam jagatir vyaptam asit tato. If you want to break it at that ma. व्याप्तमासीत् ततो देवा भयमा जग्मुरुत्तमम् जग्मुरुत्तमम् so जग्मुरुत्तमम् तैश्चासुरासृक् सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जग्मुरुत्तमम् तैश्चासुरासृक् सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जग्मुरुत्तमम् तैश्चासुरासृक् सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जग्मुरुत्तमम् तैश्चासुरासृक् सम्भूतैरसुरैः सकलं जगत् व्याप्तम् आसीत् ततो देवा भयमा जग्मुरुत्तमम् तैश्चासुरासृक् सम्भूतैरसुरैः सकलं जगत् व्याप्तम् आसीत् ततो देवा भयमा जग्मुरुत्तमम् भयमा जग्मुरुत्तमम् तान् विषन्नान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु short over the end तान् विषन्नान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु
तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु. In Kuru, just be careful. You said correctly only, but just be careful that it doesn't go long. That's all. Okay. Machchas trapata sambhutan rakta bindun mahasuran rakta bindoho is there, so put a if bindof pratich chatvam, so ich and then cha pratich chatvam vaktre nanena vegina machchastrapata sambhutan rakta bindun mahasuran rakta bindof pratichatvam vaktre nanena vegina मच्छस्त्रपात संभूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्रेणानेन वेगिना vaktrena vaktre tra वक्त्रे वा tre tra ओ वक्त्रे ओके ओके सॉरी ओके मच्छस्त्रपात संभूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना इन्नोरु वाटी चलतुमा no you got it, yes fine. मच्छस्त्रपात संभूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतिच्छत्वं वक्त्रेणानेन वेगिना मच्छस्त्रपात संभूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतिच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चर रणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः, so there you have to say that visarga because the ksha is coming after, so दैत्यः क्षीण रक्तो गमिष्यति short e भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीण रक्तो गमिष्यति भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति. Bhakshya, small ksha is there, not a full ksha. So bhakshya manas tvaya chogra na chot patsyanti chapare ityuktva tam tato devi long e shulenabhi jagana tam भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम्.
भक्ष्यमाणस्त्वया चोग्रा न चोत्पश्यन्ति चापरे Sorry, patsyanti. There's a pa and then it comes first. So patsyanti. चोत्पत्स्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजघानतं भक्ष्यमाणस्त्वया चोग्र न चोत्पत्स्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजघानतम्. The second line, Gopiji, ityuktva. There's a verse sound there. Ityuktva. Ityuktva. Correct. Yeah. Okay, I think it's written wrong. Okay. Ityuktva. Yeah. Twa. It and then a va is coming at the end. Oh, sure. Correct. Mukhena kali jagrihe rakta bijasya shonitam tatosava jaghanatha gadaya tatra chandikam. Mukhena kali jagrihe rakta bijasya shonitam tatosava jaghanatha gadaya tatra chandikam. मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकाम् मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकाम्. न चास्या वेदनां चक्रे गदा पातोल्पि कामपि short e तस्या हतस्य देहात् तु double त देहात् तु बहु सुस्राव शोणितम् न चास्या वेदनां चक्रे गदा पातोल्पि कामपि तस्या हतस्य देहात् तु बहु सुस्राव शोणितम् न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्या हतस्य देहात् तु बहु सुस्रावशोणितं न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्या हतस्य देहात् तु बहु सुस्रावशोणितम् न चास्या वेदनां चक्रे गदा पातोल्पि कामपि तस्या हतस्य देहात् तु बहु सुस्रावशोणितं न चास्या वेदनां चक्रे गदा पातोल्पि कामपि तस्या हतस्य देहात् तु बहु सुस्रावशोणितम्. यतस् ततस् तत् वक्त्रेण चामुण्डा सं प्रतिच्छति short e मुखे समुद्गता येस्या रक्तपातान् महासुराः यतस्ततस्तद् वक्त्रेण चामुण्डा सं प्रतिच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः यतस्ततस्तत् वक्त्रेण திருப்பி சொல்லுங்க ஒரு வாட்டி तद् वक्त्रेण ओके four parts यतस्ततस्तद् वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः यतस्ततस्तत् वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखेन समुद्गता no just मुखे समुद्गता येस्या रक्तपातान् महासुरः यतस्ततस्तत् वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः
ish sound there. Tam chakadath chamunda papau tasya cha shonitam devi shulena vajrena banai rasi bhir rishtibihi. Okay. Banai rasi bhir rishtibihi. तांश्चकाधात चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः Rasibhir, enadadu? रिष्टिभिः रिष्टिभिः Rishtibhi. Okay. Tamscha khadath chamunda papau tasya cha shonitam devi shulena vajrena banai rasibhir rishtibhi. Okay, va? Yeah, correct. तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः तां शखादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः तां शखादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्रिष्टिभिः जगान रक्त बीजं तं चामुण्डा पीत शोणितं स पपात मही पृष्ठे शस्त्र संघ समाहतः जगान रक्त बीजं तं चामुण्डा पीत शोणितं स पपात मही पृष्ठे शस्त्र संघ समाहतः जघान रक्त बीजं तं चामुण्डा पीतशोणितं स पपात मही पृष्ठे शस्त्रसंघ समाहतः जघान रक्त बीजं तं चामुण्डा पीतशोणितं स पपात मही पृष्ठे शस्त्रसंघ समाहतः जघान रक्तबीजं तं चामुण्डा पीतशोणितं स पपात मही पृष्ठे शस्त्रसङ्घसमाहतः जघान रक्तबीजं तं चामुण्डा पीतशोणितं स पपात मही पृष्ठे शस्त्रसङ्घसमाहतः नी रक्तश्च महीपाल रक्त बीजो महासुरः ततस्ते हर्षमतुलम, you can break it at that ma, हर्षमतुलम अवापुस्त्री दशा नृप तेषां मातृ गणो जातो ननर्ता सृंग इंग साउंड ननर्ता सृंग मदोद्धतः ओम नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता सृङ्मदोद्धतः ओम नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्तासृङ्मदोद्धतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्तासृङ्मदोद्धतः ओम मदोद्धतः मदोद्धतः the not gha. Oh, Madod, Gha liya. not gha, dha. The first madod is the first dha. Next is the dha, second dha. So madodhatah. Dhatah. Okay. Hmm. Okay. Niraktash. That's okay. Just hear the last line. Just the last line. Tesham matrugano jato nanarta sringmadodhatah. नीरक्तश्च महीपाल रक्तबीजो महासुरः
ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता शृङ्मदोत्थतः ॐ नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्ष अतुलम् अवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता शृङ्मदोत्थतः ॐ So it completes the 8th chapter. I think this is one of the toughest chapter out of the 13 months. So this thing is done. So we'll end the class here today.